श्रीकनकधारास्तोत्रं वन्दे मिन्दिरानन्दकन्दलम् अमन्दानन्दशन्दोह बन्धुरं सिन्धुराननम् अङ्गं हरेः पुलकभूषणमाश्रयन्ति मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपाप्रणिहितानि गता गतानि मालादृशोर्मधुकरीव महोत्पलेया श्यामे श्रियं दिशतु सागरशम्भवाय विश्वामरेन्द्रपदविभ्रमदानदक्ष मानन्दहेतुरधिकमुरविद्विषोऽपि ईशन्निषेधतु मयि क्षणमी क्षणार्ध आ मीलिताक्षमधिगं यमुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आके करस्थितिकनिकपक्ष्मनेत्रं भूत्यैभवेन्मम भुजङ्गषयाङ्गनायाः वाहवन्तरे मधुजितः हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याण मा वहतु मे कमलालया कालाम्बुदालिललितो रसिकैटभारेर् धाराधरे सुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः किल प्रभावान् माङ्गल्यभाजिमधुमाथिनिमन्मथेन मय्यापतेत्तदिह मन्थरमीक्षणार्धं मन्दालसञ्चमकरालयकन्यकायाः दद्यादयानुपमनो द्या द्रविणाम्बुधारा मशमिन्न किञ्चन विहङ्गसि दुष्कर्म घर्ममपनीयचिराय दूरं नारायणप्रणयनी इष्टा विशिष्टमतयोपि यया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलो पुष्टिं कृषिष्टमममममममममममम पुष्करविष्टराया गीर्देेवतेति गरुड्वजसुन्दरिति शाकं भरीति सशिषेखरवल्लभेति सृष्टि प्रलय केलिसुसंस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफल रत्यै नमोस्तु रमणीयगुणार्णवायै शक्त्यै नमोस्तु सतपात्रनिकेतनायै। पुष्ट्यै नमोस्तु पुरुषोत्तमवल्लभायै नमोस्तु नालीकनिभननायै नमोस्तु दुग्धो दधिजन्मभूत्यै नमोस्तु सोमामृतसोदरायै नमोस्तु नारायणवल्लभायै नमोस्तु हेमाम्बुजपीठिकायै नमोस्तु भूमण्डलनायिकायै नमोस्तु देवादिदयापरायै नमोस्तु सारङ्गायुधवल्लभायै नमोस्तु देव्यै भृगुनन्दनायै नमोस्तु विष्णो स्थितायै नमोस्तु लक्ष्म्यै कमलालयायै नमोस्तु दामोदरवल्लभायै नमोस्तु कान्त्यै कमलेक्षणायै नमोस्तु भूत्यै भुवनप्रसूत्यै नमोस्तु देवादिभिरर्चितायै नमोस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरिता हरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्तनोतिवचनां मानसैस्त्वां मुरारिहृदयेश्वरीं भजे सरसिजनयने सरोजहस्ते धवलतमान्शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरिप्रसीद दीर्घस्तिभिः कनककुम्भमुखावसृष्ट स्वर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथगृहिणीमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे तं करुणा अवलोकय मां किञ्चनानां प्रथमं पात्रं त्रिमं दयायाः स्तुवन्ति ये स्तुतिभिरमोभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमा गुणाधिका गुरुतरभाग्यभाजिनो भवन्ति ते भुवि बुधभाविताशयाः सुवर्णधारास्तोत्रं यच्छङ्कराचार्यनिर्मितं त्रिसन्ध्यं यः पठेन्नित्यं सकुबेरसमो भवेत् इति श्रीमच्छङ्कराचार्यविरचितं कनकधारास्तोत्रं सम्पूर्णम् ॐ शान्तिः